ओम श्री परमात्मने नमः। ओम श्री गुरुभ्यो नमः। ओम श्री ऋषिभ्यो नमः। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सर्वेभ्यो नमः। देववाणी संस्कृतं यूट्यूब चलदृश्यं प्रति भवतीनां च हार्दं स्वागतम्। मित्राणि, अद्य वयं प्रौढरचनानुवादकौमुद्याः त्रयोविंशतितमीं कक्षां पठिष्यामः। द्वाविंशतिः कक्षाः पठिताः। अद्य त्रयोविंशतितमी कक्षा वर्तते। पुस्तकम् उद्घाटयतु। गतकक्षायां चतुर्थस्य अभ्यासस्य शब्दकोशः पाठितः। शोभनम्। शब्दकोशे संज्ञावाचिनः शब्दाः आसन्, धातवः आसन्, अव्ययाः आसन्, विशेषणवाचकाः शब्दाः अपि आसन्। मया उक्तं यत् सम्पूर्णस्य शब्दकोशस्य स्मरणं कर्तव्यम्। आशासे कृतं स्यात् भवद्भिः भवतीभिश्च। चलन्तु। तदनन्तरं हरिशब्दस्य भूपतिशब्दस्य च रूपाणि अपि स्मारितानि। आवृत्तिः कारिता। स्मरणं तु पूर्वतः एव विद्यते। रचनानुवादकौमुदी पुस्तके हरिशब्दस्य भूपतिः शब्दस्य च रूपाणि स्मृतानि। अद्य अस्यां कक्षायाम् इतः पठिष्यामः। अत्र डॉक्टर कपिलदेव महोदयः कथयति, भू तथा अन्य तत्सम धातुओं के विधिलिंग के रूप स्मरण करो। शोभनम्। सः कथयति, भूधातोः विधिलिंग लकारे यानि रूपाणि भवन्ति तानि स्मर्तव्यानि। केवलं विधिलिंग लकारस्य अन्य तत्सम अर्थात भूधातुना सदृशाः ये धातवः सन्ति
यथा भूधातोः रूपाणि भवन्ति तथैव येषां धातूनां रूपाणि भवन्ति ते धातवः तत्समाः धातवः धातवः। अस्तु, सर्वप्रथमं भूधातोः विधिलिङ्गलकारस्य रूपाणि पश्यामः। पृष्ठे अस्मिन्नेव पुस्तके भूधातोः 10 लकारेषु रूपाणि अत्र लिखितानि सन्ति। तेषु एकः लकारः विधिलिङ्गलकारः अपि वर्तते। शोभनम्, अत्र पश्यतु। विधिलिङ् विधिलिङ् लकारस्य अर्थः भवति आज्ञा या चाहिए। भूधातोः प्रथम पुरुषस्य, मध्यम पुरुषस्य, उत्तम पुरुषस्य एकवचनं, द्विवचनं, बहुवचनम् एवं अत्र विभागः वर्तते। अस्तु, पश्यतु। भवेत्, भवेतां, भवेयुः, भवेः, भवेतं, भवेत, भवेयं, भवेव, भवेम। शोभनम्। होवे अथवा होना चाहिए। भूधातोः अर्थ अस्ति सत्ता, होना, तो चाहिए, होना चाहिए। शोभनम्। तत्समाः, भूसमाः, भूसमाः अहम् अत्र दर्शयामि। अनेके धातवः सन्ति, तेषु केचित् धातवः अल्पशः अत्र दर्श्यन्ते। पश्यतु। लिख धातुः, लिखना, यथा भूधातो रूपाणि भवन्ति 10 लकारेषु तथा एव लिख धातोऽपि भवन्ति। यथा भवेत्, भवेतां, भवेयुः इदानीं दृष्टं। लिख धातोः किं भवति? लिखेत्, लिखेतां, लिखेयुः, लिखेः, लिखेतं, लिखेत, लिखेयं, लिखेव, लिखेम। शोभनं, मया पूरितं। तथैव क्रीड, क्रीड में खेलना, क्रीडनं, क्रीड धातोः अपि भू धातुना सदृशानि रूपाणि भवन्ति। क्रीडेत्, क्रीडेतां, क्रीडेयुः, क्रीडेः, क्रीडेतं, क्रीडेत, क्रीडेयं, क्रीडेव, क्रीडेम। गम, जाना, गच्छेत्, गच्छेतां, गच्छेयुः, गच्छेः, गच्छेतं, गच्छेत, गच्छेयं, गच्छेम, गच्छेव, गच्छेम। हस, तथैव हसना, हसनं, हा, हसेत्, हसेतां, हसेयुः, हसेः, हसेतम, हसेत, हसेयं, हसेव, हसेम। दृश्य, देखना, दर्शनं। दृश्य धातो रूपाणि चालयामः तदा पश्य आदेशः भवति। पश्येत्, पश्येतां, पश्येयुः, पश्येः, पश्येतं, पश्येत, पश्येयं, पश्येव, पश्येम। तथैव पत् धातु वर्तते गिरना, पतनं। पतेत्, पतेतां,
पतेयुः पतेः पतेति पतेतं पतेत पतेयं पतेव पतेम। तथैव धाव दौड़ना, धावनम धावेत धावेतां धावेयुः धावेः धावेतं धावेत धावेयं धावेव धावेम। तथैव अस्ति वद धातुः बोलना, वदनम भाषणम कथनम। वदेत वदेतां वदेयुः वदेः वदेतं वदेत वदेयं वदेव वदेम। रक्ष रक्षा करना, रक्षणम। रक्षेत रक्षेतां रक्षेयुः रक्षेः रक्षेतं रक्षेत रक्षे रक्षेयं रक्षेव रक्षेम। पा पिब पीना, पिबेत पिबेतां पिबेयुः पिबेः पिबेतं पिबेत पिबेयं पिबेव पिबेम। भ्रम घूमना, भ्रमणम। भ्रमेत भ्रमेतां भ्रमेयुः भ्रमेः भ्रमेतं भ्रमेत भ्रमेयं भ्रमेव भ्रमेम। शोभनम्। इतोपि अनेके धातवः सन्ति। शोभनम्। परन्तु अत्र केचित् एव दर्शिताः उदाहरणरूपेण। अस्तु, एतत् सर्वं तु रचनानुवादकौमुदी पुस्तके पठितम् अस्ति। शोभनं। नूतनं किमपि नास्ति, सर्वं पुरातनं। चलन्तु अग्रे किं कथयति डॉक्टर कपिल देव महोदयः पश्यामः। तृतीयं, दृश्य धातु के रूप स्मरण करो। दृश्य धातु लट लोट लंग विधिलिंग इत्येतेषु लकारेषु दृश्य धातोः स्थाने पश्य पश्य इति कृत्वा रूपाणि चलन्ति। अवशिष्टेषु लकारेषु दृश्य धातोः एव रूपाणि भवन्ति। अर्थः तु समानः अस्ति। शोभनम्। देखो धातु संख्या 7, ठीक है। पृष्ठे अस्मिन्नेव पुस्तके धातुरूपाणि प्रदत्तानि सन्ति। तत्र 7म संख्यायां दृश्यधातोरूपाणि सन्ति। शोभनं। चलन्तु तत्रैव पश्यामः। भवन्तः भवत्यश्च अपि पुस्तके स्वस्वपुस्तके पश्यन्तु। एवम् अस्ति। शोभनं। दृश्य देखना, भू के तुल्य। सूचना, लट आदि में दृश्य को पश्य होगा, अर्थात लट लोट लंग विधिलिंग इत्येतेषु चतुर्षु लकारेषु दृश्य इत्यस्य स्थाने पश्य पश्य इति आदेशः भवति। पश्य इति शब्देन सह रूपाणि चलन्ति। आगच्छन्तु आवृत्तिं कुर्मः। स्मरणं तु रचनानुवादकौमुदौ एव कौमुद्याम् एव कृतम्। लट् पश्यति पश्यतः पश्यन्ति पश्यसि पश्यथः पश्यथ पश्यामि पश्यावः पश्यामः। तारस्वरेण वदन्तु। तारस्वरेण। लोट् लकारः पश्यतु पश्यतां पश्यन्तु पश्य पश्यतं पश्यत पश्यानि पश्याव पश्याम। विधिलिंग लकारः पश्येत्
पश्येताम, पश्येयुः, पश्येः, पश्येतम, पश्येत, पश्येयं, पश्येव, पश्येम। इदानीम् अत्र प्रथम पुरुषस्य एव रूपाणि अत्र लिखितानि सन्ति, परम् अवशिष्ट मध्यम उत्तम पुरुषाणामपि रूपाणि अहम् उच्चारयिष्यामि। लृट् लकारः द्रक्ष्यति, द्रक्ष्यतः, द्रक्ष्यन्ति, द्रक्ष्यसि, द्रक्ष्यथः, द्रक्ष्यथ, द्रक्ष्यामि, द्रक्ष्यावः, द्रक्ष्यामः। लुट् लकारस्य द्रष्टा, द्रष्टारौ, द्रष्टारः, द्रष्टा, द्रष्टासि, द्रष्टास्थः, द्रष्टास्थ, द्रष्टास्मि, द्रष्टास्वः, द्रष्टास्मः। आशीर्लिंग, आशीर्लिंग। दृश्यात्, दृश्यास्तां, दृश्यासुः, दृश्याः, दृश्यास्तं, दृश्यास्त, दृश्यासं, दृश्यास्व, दृश्यास्म। शोभनम्। लिङ् लकारः अद्रक्ष्यत्, अद्रक्ष्यताम्, अद्रक्ष्यन्, अद्रक्ष्यः, अद्रक्ष्यतम्, अद्रक्ष्यत, अद्रक्ष्यम्, अद्रक्ष्याव, अद्रक्ष्याम। अस्तु, अग्रे लिट् लकारः ददर्श, ददृशतुः, ददृशुः, ददर्शिथ, दद्रष्ट, ददृशथुः, ददृश, ददर्श, ददृशिव, ददृश्यम। अत्र मध्यम पुरुषे एकवचने रूपद्वयं भवति, ददर्शिथ अथवा दद्रष्ट। रूपद्वयम्। अन्येषु वचनेषु, अन्येषु पुरुषेषु एकम् एकं भवति। लुङ् लकारः अदर्शत्, अदर्शताम्, अदर्शन्, अदर्शः, अदर्शतम्, अदर्शत, अदर्शम्, अदर्शाव, अदर्शाम। लुङ् लकारस्य प्रत्येकस्य वचनस्य, प्रत्येकं वचनस्य सर्वेषु पुरुषेषु रूपद्वयं भवति। अत्र क विभागे एकं रूपं प्रदर्शितम्। इदानीं ख विभागे द्वितीयमपि। अद्राक्षीत्, अद्राष्टाम्, अद्राक्षुः, अद्राक्षीः, अद्राष्टम्, अद्राष्ट, अद्राक्षम्, अद्राक्ष्व, अद्राक्ष्म। अर्थ समानः अस्ति। भवान् एतद् रूपमपि प्रयोक्तव्यम्, एतद् रूपमपि प्रयोक्तव्यम्, समानार्थी। शोभनम्। चलन्तु, दृश् धातुः तत्रैव लिखितम् अस्ति। चर पठके तुल्य, अत्र लिखितम् अस्ति। दृश् धातु के रूप स्मरण करो, चर पठके तुल्य। चर धातोऽपि रूपाणि एव भवन्ति, तथा पठ धातोऽपि रूपाणि तथैव भवन्ति। आगच्छन्तु, प्रथमं पठ धातु रूपाणि पश्यामः, तदनन्तरं चर धातु। चर धातु रूपाणि अस्मिन् पुस्तके न सन्ति, परम् अहम् उच्चारणं करिष्यामि। सर्वे ध्यानेन शृण्वन्तु। प्रथमं पठ धातोः पश्यामः रूपाणि। पठ धातु रूपाणि अत्र क्रमे द्वितीया संख्या अस्ति तत्र धातुरूपे। पठ पढ़ना भू के तुल्य। लट् पठति, पठतः, पठन्ति, पठसि, पठथः, पठथ, पठामि, पठावः, पठामः। लोट् पठतु,
पठतां पठन्तु, पठ पठतं पठत, पठानि पठाव पठाम। लङ् लकारः अपठत् अपठताम् अपठन्, अपठः अपठतम् अपठत, अपठम् अपठाव अपठाम। विधिलिङ् पठेत् पठेतां पठेयुः, पठेः पठेतं पठेत, पठेयं पठेव पठेम। शोभनं चलतु। लिट् लकारः पूर्ववत् प्रथम पुरुषस्य एव रूपाणि अत्र प्रदत्तानि सन्ति। लिट् लकारः पठिष्यति पठिष्यतः पठिष्यन्ति, पठिष्यसि पठिष्यथः पठिष्यथ, पठिष्यामि पठिष्यावः पठिष्यामः। लुट् लकारः पठिता पठितारौ पठितारः, पठितासि पठितास्थः पठितास्थः, पठितास्मि पठितास्वः पठितास्मः। आशीलिङ् पठ्यात् पठ्यास्तां पठ्यासुः, पठ्याः पठ्यास्तं पठ्यास्त, पठ्यासं पठ्यास्व पठ्यास्म। लृङ् लकारः अपठिष्यत् अपठिष्यताम् अपठिष्यन्, अपठिष्याः अपठिष्यतम् अपठिष्यात, अपठिष्यम् अपठिष्यम् अपठिष्याव अपठिष्याम। लिट् लकारः पपाठ पेठतुः पेठुः, पेठिथ पेठतुः पेठ, पपाठ पपठ पेठिव पेठिम। अत्र उत्तम पुरुषस्य एकवचने रूपद्वयं भवति, अन्यत्र एकम् एकम्। चलन्तु। लुङ् लकारः अत्रापि लुङ् लकारे रूपद्वयं रूपद्वयं भवति। प्रत्येकं वचनस्य प्रत्येकस्य पुरुषस्य, प्रत्येकं पुरुषस्य मुखात् प्रत्येकस्य न भवति, प्रत्येकस्य शब्दः अशुद्धः अस्ति, प्रत्येकं भवति। प्रत्येकं वचनस्य प्रत्येकं पुरुषस्य, परन्तु कदाचित् ध्यानं न गच्छति, तदा एवं निस्सरति मुखात्। परम् अशुद्धः शब्दः अस्ति, प्रत्येकस्य न भवति, प्रत्येकं भवति। शोभनम्। लुङ् लकारं प्रथमम् अपाठ अपाठीत् अपाठिष्टाम् अपाठिषुः, अपाठीः अपाठिष्टम् अपाठिष्ट, अपाठिषम् अपाठिष्व अपाठिष्म। द्वितीयं रूपं भवति, तत्र केवलम् एकं कार्यं कर्तव्यम्। अत्र दीर्घा अस्ति, सर्वत्र दीर्घा अस्ति, पा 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 पा। द्वितीये रूपे अत्र ह्रस्वः करणीयः, ह्रस्वः। अपठीत् एवं सर्वत्र अपठीत् अपठिष्टाम् अपठिषुः, अपठीः अपठिष्टम् अपठिष्ट, अपठिषम् अपठिष्व अपठिष्म। द्वितीयं रूपमपि सम्पन्नम्। चलन्तु। ये पठ धातुः। इदानीम् अस्ति चर् धातुः। चर् धातोः रूपाणि पठ धातोः यथा रूपाणि भवन्ति तथैव भवन्ति, परं लुङ् लकारे लिट् लकारे किञ्चित् पृथक् भवन्ति।
मया पूर्वमपि रचनानुवादकौमुद्याः कक्षासु उक्तम्। एतत् पुस्तकमस्ति रूपचन्द्रिका। शोभनं रूपचन्द्रिका। अत्र अधिकांशतः सर्वेषां शब्दानां सर्वेषां नाम ये प्रयोगे विद्यन्ते प्रायः तेषां रूपाणि तथैव धातूनामपि। ये धातवः संस्कृत साहित्ये आधिक्येन प्रयुज्यन्ते तेषां सर्वेषां धातूनाम् अत्र रूपाणि दत्तानि सन्ति। शोभनम्। अत्र चल धातोः रूपं तु नास्ति। चर धातोः चल धातुः अस्ति, तस्य रूपाणि सन्ति। अहम् आगामिन्यां कक्षायां लिट् लकारस्य लुङ् लकारस्य लृङ् लकारस्य लुट् लकारस्य लृट् लकारस्य आशीर् लिङ् लकारस्य च रूपाणि अत्र लिखित्वा अत्रैव दर्शयिष्यामि। शोभनं। तदा सौविध्यं भविष्यति, सर्वेषां सौविध्यं भविष्यति। इतोपि उच्चारणमपि करिष्यामि। शोभनं। चर धातो रूपाणि आगामिन्यां कक्षायां पाठयिष्यामि। इदानीं मया न लेखितम्। अस्तु, तो अद्य अत्रैव समापनं कुर्मः। आगामिन्यां कक्षायां चर धातो रूपाणि द्रक्ष्यामः। पुनः ये नियमाः सन्ति तान् पठिष्यामः। शोभनम्। अस्तु, सर्वेभ्यो नमः।